सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आता धूप आरती सुरू होत आहे। सर्वांनी एका सुरात आरती म्हणावी। अब धूप आरती शुरू हो रही है, आप सब एक सुर में आरती गाइए। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आरती साई बाबा सौख्यदातार देवाय चरण रजातनी जाबादासा विसावाय भंता विसावाय आरती साई बाबा लालुनी आनंद ससबरूपे राय नंग मुमुक्षुजनादामे निज डोळा श्रीरंग भोळा श्रीरंग आरती साई बाबा जयामनी जैसा भाव तया तैसा अनुभव कामिसी दया घना ऐसी तुझे माव तुझे माव आरती साई बाबा तुमचे नाम ध्याता हरे संस्कृति व्यताय अगाध तव करणी मार्ग दाविसी अनाथाय दाविसी अनाथाय आरती साई बाबा कलियुगे अवतार सगुण पर ब्रह्म साजार अवतीर्ण झालासे स्वामी दत्त दिगंबर दत्त दिगंबर आरती साई बाबा आठा दिवसा गुरुवारी भक्त करी देवारी प्रभु पद पावया भव भय निवारी भय निवारी आरती साई बाबा माझा निज द्रव्य ठेवाय तव चरण रज सेवाय मागने ते आता तुम्हा देवाधिदेवाय। देवाधिदेवाय आरती साई बाबा। इच्छित दीन जातक निर्मल तोय निज सुख पाजवे माधवाय समय आपुली भाग आपुली भाग आरती साई बाबा। सौख्यदातार जीवाय चरण रजतनि द्यावादासा विसावाय मता विसावाय आरती साई बाबा। शिरडी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर। शुद्ध भक्ती चंद्र भागा भाव पुंडली गजागा पुंडली गजागा भाव पुंडली गजागा। याहो याहो अवघे जन करू बाबांशी वंदन साई से वंदन करू बाबांशी वंदन। गणू मने बाबा साई धाव पाव माझे आई पाव माझे आई धाव पाव माझे आई। घालिंगलो डांगण वंदे न चरण डोळ्यान पाहिन रूप तुझे प्रेमे आलिंगन आनंद भोजन भावे वाळीन मने मनामा। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मा प्रकृतिस्वभाव करोमि यद्यत् सकलपरस्मै नारायणायति समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरे श्रीधरं माधवं गोपिकावल्लभं जानकी नायकं रामचन्द्रं भजे। हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे। श्री गुरुदेव दत्त अनंता तुला ते कसे रे नमावे अनंता तुला ते कसे रे नमावे। अनंत मुखांदासने शेष गाता नमस्कार साष्टांग श्री साई दादा। स्वरावे मनी त्वत्पदानित्यभावे पुरावे तरी भक्ति साठी स्वभावे धरावे नगातारुणिवाय ताता नमस्कार साष्टांग श्री साई नाथा। वसे दो सदा वया संत लीला दिसे आज्ञलोकांबरे दो जनाला परे अंतरे ज्ञान कैवल्य दाता नमस्कार साष्टांग श्री साई नाथा। वरालादला जन्म मानवाचा नरासार्थका साधने भूत साचा नरो साई प्रेमा गया अंता नमस्कार साष्टांग श्री साई नाथा। रामे करे सान अल्पज्ञ बाणा रामे अमादन चुंबो निघाला मुखे गाल प्रेमे खरा ग्रास आता नमस्कार साष्टांग श्री साई नाथा। सुराधिकजांच्या पदाबंदिताते सुखाधिकजांते समानत्व देते। प्रयागादितीर्थे पदेन होता। नमस्कार साष्टांग श्री साईनाथा तुझ्या ज्या पदा पाहता गोपबाली सदा रंगलीचे स्वरूपे मिळाले। करे रास क्रीडा समे कृष्णनाथा नमस्कार साष्टांग श्री साईनाथा तुला मागतो मागणे एक द्यावे करा जोडितो दीन अत्यंत भावे। भवे मोहनी राजा तारी आता नमस्कार साष्टांग श्री साईनाथा। आई साहेबा साई दिगंबरा अक्षय रूप अवतारा सर्व व्यापक तू श्रुतिसारा अनुसयाद्रि कुमारा बाबा येवा काशे सारजप प्रतिदिवसे कोल्हापुर भिक्षेसी निर्मल नदी गंगा जलप्राशी निदरा माहुर देशी ऐसा येवा झोळे लोपत सेवा करे त्रिशूल डमरुधारी भक्ता वरद सदा सुखकारी देशील मुक्ती चारी ऐसा येवा पाये पादुका जपमाला कमंडलो मृगझाला धारण करशे नागजटा मुकुट शोभतो माथा ऐसा येवा तत्पर तुझाया जे ध्यानी अक्षय त्यांचे सदनी लक्ष्मी वास करे दिन रजनी राक्षसे संकट वारुणी ऐसा येवा या परिध्यान तुझे गुरुराया दृश्य करे नयनाया गुरुनानंद सुखे गाया लाविसे हरि गुण गाया ऐसा येवा साई दिगंबरा अक्षय रूपावतारा सर्व व्यापक तू श्रुतिसारा अनुसयात्रि कुमारा बाबा येवा सदा सत्स्वरूपं चिदानन्दकन्दं जगत्संवस्थान संवारहेतु समर्थे मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथं भवतमां सवितमां समार्तण्डमेद्यं मनोवागतीतं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणत्वां नमामीश्वरं सद्गुरुं साईनाथं भवाम्भोधिमग्नार्दितानां जनानां स्वमादाश्रितानां समर्थे प्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथं सदानीं वृक्षस्य मूलाधिवासात् सुदास्राविनन्देतमप्यप्रियन्तं तरुकल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या समर्यादि सेवां ऋणां कुर्वतां भूतिमुक्ते प्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं अनेकाश्रुतातर्क्यलीलाविलासै समावेश्रुतेशान भास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं। नमामीश्वरं सद्गुरुं साईनाथं सतां विश्रमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नपदभिः जनामोदनं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनार्थं पुनीतः प्रभोऽहं नमामीश्वरं सद्गुरुं साईनाथम्। श्री साई कृपानिधे सर्वार्थ सिद्धि प्रदा युष्मत्पादरज प्रभावमतुलं धाता विवत्ताक्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्राप्तोऽस्मि प्रभो श्रीमत् साई परेश पादकमलान् ज्ञानच्छरण्यं मम साई रूपधर राघवोत्तम भक्त काम विबुधद्रुमं प्रभो माययोपहत चित्त शुद्धये चिन्तयाम्यवहर्निशं मुदा शरत्सुधांशु प्रतिमं प्रकाशं कृपाकपात्रं तव साईनाथ त्वदीय पादाब्ज समाश्रितानां स्वच्छाययातामपपाकरोतु उपासना देवत साईनाथ तवैर्मयो वा सनिनासुतस्त्वं रमे मनोर्मे तव पादयुगमे भृङ्गो यथाब्जे मकरन्दलुप्तः अनेक जन्मार्जित पाप संशयोर् भवेत् भवद्पाद सरोज दर्शनात् क्षमस्व सर्वान् अपराध पुण्यकान् प्रसीद साई सद्गुरो दयानिधे श्री साईनाथ चरणामृत बोध चित्तात् सदपाद सेवनरतः सततं च भक्त्या संसार जन्य दुरितो धवनेर्वदास्ते कैवल्यधाम परमं समवाप्नुवन्ति। स्तोत्रमेतत् पठेत् भक्त्या यो नरस्तं मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवेत् ध्रुवम्। रुषो मम प्रियाम्बिका मजबरी पिताये रुषो रुषो मम प्रियांगना प्रियसुतात्मजाये रुषो रुषो भगिनी बन्धुहि श्वशुर सासुमाये रुषो दत्त गुरु साई मा मजबरे कदी रुषो उषो न सुनमायित्या मजन भ्रातृजाया पुषो पुषो न प्रिय सोय रे प्रिय सगे न ज्ञाति पुषो पुषो सुरधनासका स्वजननाप्त बन्धो पुषो हरि न गुरु साई मा मजबरी कदी रुषो कुसो न बला मूले तरुण रुद्धहीना पुषो पुषो न गुरु दाकुटे मजन थोरसाने पुषो पुषो न जबले बुरे सुजन साधुहीना पुषो हरि न गुरु साई मा मजबरी कदी रुषो रुषो चतुर तत्त्ववित् विबुध प्राज्ञ ज्ञानी रुषो रुषो हि विदुषी स्त्रिया कुशल पंडिता हि रुषो रुषो महिपति यति भजत तापसी रुषो। न दत्त गुरु साई मा मजवरी कधी रुसो। रुसो कवि ऋषि मुनि अनघ सिद्ध योगी रुसो। रुसो हि गृह देवता निकुल ग्राम देवी रुसो। रुसो खल पिशाचहि मलिन डाकिनी रुसो। न दत्त गुरु साई मा मजवरी कधी रुसो। रुसो मृग गद कृमि अखिल जीव जंतु रुसो। रुसो वितप प्रस्तरा अचल आप रुसो। रुसो खपवनाग्निवार अवनि पंचतत्वे रुसो। न दत्त गुरु साई मा मजवरी कधी रुसो। रुसो विमल किन्नरा अमल यक्षिणी रुसो। रुसो शशि खगानि गगनि तारकाहि रुसो। रुसो अमर राजहि अदय धर्म राजा रुसो। न दत्त गुरु साई मा मजवरी कधी रुसो। रुसो मन सरस्वती चवल चित्त ते रुसो। रुसो बपुदिशाखिला कठिन काल तो ही रुसो। रुसो सकल विश्व ही मयि तो ब्रह्म गोल रुसो। न दत्त गुरु साई मा मजवरी कधी रुसो। विमूढ मनुनि हसो मदन मत्सराहि रसो। पदाभिरुचि हसो जनन कर दमीना भसो। न दुर्गा धृति चाधसो अशिव भाव मागे घसो। प्रपंच मन हे रुसो दृढ़ विरक्ति चित्ते नसो। पुनाचि गृणानसो न च स्पृहा कशाचि असो। सदैव हृदये वसो मनसि ध्यानि साई वसो। पदे प्रणय रसो निखिल दृश्य बाबादिसो। न दत्त गुरु साई मा उपरि याचने रुसो। हरि ओम यज्ञेन यज्ञमय दण्डदेवा सानि धर्माणि प्रथमानि आसन्न हेहनाकं महिमान सचन्द यत्र पुरवे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसंयस्साहिने नमो वयं वै श्रवणाय कुर्महे। समे कामान् काम कामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराज वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति श्रां भोजं स्वाराज्यं वैराज्यं पारमेष्ठमराज्यं महाराज्यमाधिपत्यमयं समन्तपर्यात्। एषा सार्वभौमः सार्वा विशान्तादात् परार्धात् वै समुद्रपर्यन्ताय एकराळितरपेशलोको विगीतो मरुतः परवेष्टारो मरुतस्यावसंगृहे। आविश्वतस्य कामप्रे विश्वे देवा सभासदयति। श्रीनारायण वासुदेवाय सचिदानंद सद्गुरु साईनाथ महाराज की जय। करचरण कृतं वा कायजं कर्मजं वा श्रवणेन वा मानसं वा परार्थं विहितं विहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री प्रभु साईनाथ श्री सचिदानंद सद्गुरु साईनाथ महाराज की जय। राजा श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। आन एतु मनः पुनः कृतवे दक्षाय जीवसे जो अक्षसूर्यान्द्रेशे आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं लोपजायते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। चन्दनम् त्वां गन्धर्वा अखणस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विदमान्यक्ष्मादमुच्यतो। चन्दनम् अर्पयामि। चन्दनस्योपरि अक्षताम् अर्पयामि। अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर। सौभाग्यद्रव्यम् अर्पयेत्। कुलायिनी घृतवती पुरान्धिः स्योने सीदसदने पृथिव्याः अभितवा रुद्रावसवोग्रेणान्त्विमा ब्रह्मपीपिः सौभगायाश्विना ध्वरजो सादयतामि हत्वा। सौभाग्यद्रव्यम् अर्पयामि। जहा फले नीरजा अफला अफुकपाजाश्च पुकबेनेः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगोहसः ऋतुकालोद्भव प्राप्त पुष्पम् अर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले नैवेद्यं निवेदयामि। अन्नपतेन्नस्य नो देशनमेव स्याश्कमीनः प्रप्रदातारन्तारिख उरजन्नो धेहि द्विपदे च दुःखपदे। चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुद्रां प्रादर्श ग्रासमुद्रायां ऋतन्त्वा सत्येन परिसिञ्चामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पाणिं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वकं नमस्करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। यांचा वापर करावा। तसेच VIP पास धारकांनी नवीन दर्शन लाइन गेट नंबर 6 चा वापर करावा। सभी साई भक्तों से नम्र निवेदन है कि वे नई दर्शन लाइन गेट नंबर 7 और 8 का उपयोग करें और VIP पास धारक गेट नंबर 6 नई दर्शन लाइन का उपयोग करें। All Sai devotees are requested to use gate number 7 and 8 of new darshan line for Shri Sai Baba's darshan, and VIP pass holder should use gate number 6 for Shri Sai Baba's darshan. Jai Sai Nath.